अथ पितृसूक्तम्। ऋषिः शङ्खो यामायनः देवतापितरः त्रिष्टुप् तथा जगति छन्दांसि। ॐ उदीरतामवर उत्परास उन्मध्यमाः पितरः सोम्यासः असुम्य ईयुरवृकारितज्ञास्ते नो अवन्तु पितरो हवेषु। इदं पितृभ्यो नमो अस्त्वद्य ये पूर्वासो य उपरास ईयुः ये पार्थिवे रजस्या निषत्ता ये वा नूनं सुवृजनासु विक्षु। आहं पितॄन् सुविदतरां अवित्सि न पातं च विक्रमणं च विष्णोः वरिहिषदो ये स्वधया सुतस्य भजन्त पित्वस्त इहागमिष्ठाः। वरिहिषदः पितर ऊत्यर्वागिमा वो हव्या चक्रिमाजुषध्वम् त आगतावसा शन्तमेनाथानः शम्योररपो दधात। उपहूताः पितरः सोम्यासो बर्हिष्येषु निधिषु प्रियेषु त आगमन्तु त इह श्रुवन्त्वधि ब्रुवन्तु तेवन्त्वस्मान् आच्याजानुदक्षिणतो निषद्येमं यज्ञमभिगृणीत विश्वे। माहिंसिष्ट पितरः केनचिन्नो यद्ब आगः पुरुषता कराम। आसीनासो अरुणीनामुपस्थे रयिं धत्त दाशुषे मर्त्याय। पुत्रेभ्यः पितरस्तस्य वस्वः प्रयच्छतो त इहोर्जं दधात। येनः पूर्वे पितरः सोम्यासो नूहिरे सोमपीठं वसिष्ठाः तेभिर्यमः सम्रराणो हवीषु षण्णुषद्भिः प्रतिकाममत्तु। ये तात्रिषुर्देवतराजेहमाना होत्राविद स्तोमतष्टासो अर्कैः आग्नेयाहि सुविदत्रेभिर्वाङ्सत्यैः कव्यैः पितृभिर्घर्मसद्भिः। ये सत्यासो हविरदो हविष्पा इन्द्रेण देवैः सरथं दधानाः आग्नेयाहि सहस्रं देववन्दैः
परैः पूर्वैः पितृभिर्घर्मसद्भिः अग्निष्वात्ताः पितर एह गच्छत सदः सदः सदत सुप्रणीतयः अत्ताहवींषि प्रयतानि वर्हिष्यथा रयिं सर्ववीरं दधातन त्वमग्न ईळितो जातवेदो वाड्डव्यानि सुरभीणि कृत्वे प्रादाः पितृभ्यः स्वधयाते अक्षन्नद्धि त्वं देव प्रयताहवींषि ये चेह पितरो ये च नेह यांश्च विद्म याम् उच न प्रविद्म त्वं वेत्थ यति ते जातवेदः स्वधाभिर्यज्ञं सुकृतं जुषस्व ये अग्निदग्धा ये अनग्निदग्धा मध्ये दिवः स्वधया मादयन्ते तेभिः स्वराळसुनीतिमेतां यथावशं तन्वं कल्पयस्व ॐ शान्तिः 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 सर्वपितृभ्यो नमः ॐ ब्रह्मा तृप्यताम् ॐ विष्णुस्तृप्यताम् ॐ रुद्रस्तृप्यताम् ॐ प्रजापतिस्तृप्यताम् ॐ देवास्तृप्यन्ताम् ॐ छन्दांसि तृप्यन्ताम् ॐ वेदास्तृप्यन्ताम् ॐ ऋषयस्तृप्यन्ताम् ॐ पुराणाचार्यास्तृप्यन्ताम् ॐ गन्धर्वास्तृप्यन्ताम् ॐ इतराचार्यास्तृप्यन्ताम् ॐ संवत्सरः सावयवस्तृप्यताम् ॐ देव्यस्तृप्यन्ताम् ॐ अप्सरसस्तृप्यन्ताम् ॐ देवानुगास्तृप्यन्ताम् ॐ नागास्तृप्यन्ताम् ॐ सागरास्तृप्यन्ताम् ॐ पर्वतास्तृप्यन्ताम् ॐ सरितस्तृप्यन्ताम् ॐ मनुष्यास्तृप्यन्ताम् ॐ यक्षास्तृप्यन्ताम् ॐ रक्षांसि तृप्यन्ताम् ॐ पिशाचास्तृप्यन्ताम् ॐ सुपर्णास्तृप्यन्ताम् ॐ भूतानि तृप्यन्ताम् ॐ पशवस्तृप्यन्ताम् ॐ वनस्पतयस्तृप्यन्ताम् ॐ ओषधयस्तृप्यन्ताम् ॐ भूतग्रामश्चतुर्भिदस्तृप्यताम् अथ ऋषितर्पणम् ॐ मरीचिस्तृप्यताम् ॐ अत्रिस्तृप्यताम् ॐ अंगिरास्तृप्यताम् ॐ पुलस्त्यस्तृप्यताम् ॐ पुलहस्तृप्यताम् ॐ
ॐ क्रतुस्तृप्यताम् ॐ वसिष्ठस्तृप्यताम् ॐ प्रचेतास्तृप्यताम् ॐ भृगुस्तृप्यताम् ॐ नारदस्तृप्यताम् ॐ सनकस्तृप्यताम् ॐ सनन्दनस्तृप्यताम् ॐ सनातनस्तृप्यताम् ॐ कपिलस्तृप्यताम् ॐ आसुरिस्तृप्यताम् ॐ बोढुस्तृप्यताम् ॐ पञ्चशिखस्तृप्यताम्। अथ पितृतर्पणम्। ॐ कव्यवाडवानलस्तृप्यताम् इदं सतिलं जलं गङ्गाजलं तस्मै स्वधा नमः तस्मै स्वधा नमः तस्मै स्वधा नमः। ॐ सोमस्तृप्यताम् इदं सतिलं जलं गङ्गाजलं वा तस्मै स्वधा नमः तस्मै स्वधा नमः तस्मै स्वधा नमः। ॐ यमस्तृप्यताम् इदं सतिलं जलं गङ्गाजलं तस्मै स्वधा नमः तस्मै स्वधा नमः तस्मै स्वधा नमः। ॐ अर्यमा तृप्यताम् इदं सतिलं जलं गङ्गाजलं तस्मै स्वधा नमः तस्मै स्वधा नमः तस्मै स्वधा नमः। ॐ अग्निष्वात्ताः पितरस्तृप्यन्ताम् इदं सतिलं जलं गङ्गाजलं तेभ्यः स्वधा नमः तेभ्यः स्वधा नमः तेभ्यः स्वधा नमः। ॐ सोमपाः पितरस्तृप्यन्ताम् इदं सतिलं जलं गङ्गाजलं तेभ्यः स्वधा नमः तेभ्यः स्वधा नमः तेभ्यः स्वधा नमः। ॐ बर्हिषदः पितरस्तृप्यन्ताम् इदं सतिलं जलं गङ्गाजलं तेभ्यः स्वधा नमः तेभ्यः स्वधा नमः तेभ्यः स्वधा नमः। अथ यमतर्पणम्। ॐ यमाय नमः ॐ यमाय नमः ॐ यमाय नमः। ॐ धर्मराजाय नमः ॐ धर्मराजाय नमः ॐ धर्मराजाय नमः। ॐ मृत्यवे नमः ॐ मृत्यवे नमः ॐ मृत्यवे नमः। ॐ अन्तकाय नमः ॐ अन्तकाय नमः ॐ अन्तकाय नमः। ॐ वैवस्वताय नमः ॐ वैवस्वताय नमः ॐ वैवस्वताय नमः। ॐ कालाय नमः ॐ कालाय नमः ॐ कालाय नमः। ॐ सर्वभूतक्षयाय नमः ॐ सर्वभूतक्षयाय नमः ॐ सर्वभूतक्षयाय नमः। ॐ औदुम्बराय नमः ॐ औदुम्बराय नमः ॐ औदुम्बराय नमः। ॐ दध्नाय नमः ॐ दध्नाय नमः ॐ दध्नाय नमः। ॐ नीलाय नमः ॐ नीलाय नमः ॐ नीलाय नमः। ॐ परमेष्ठिने नमः ॐ परमेष्ठिने नमः ॐ परमेष्ठिने नमः। ॐ ब्रिकोदराय नमः ॐ ब्रिकोदराय नमः ॐ ब्रिकोदराय नमः। ॐ चित्राय नमः ॐ चित्राय नमः
ॐ चित्राय नमः। ॐ चित्रगुप्ताय नमः। ॐ चित्रगुप्ताय नमः। ॐ चित्रगुप्ताय नमः। अथ मनुष्य पितृतर्पणम्। पितरों के तर्पण करने के पूर्व निम्नांकित मंत्र से हाथ जोड़कर प्रथम उन पितरों का आवाहन करें। ओम उषन्त्वा निधीमह्युषन्तः समिधीमहि उषन्नुषत आवह पितॄन् हविषे अत्तवे। ओम आयन्तु नः पितरः सौम्यासो अग्निष्वात्ताः पथिभिर्देवयानैः अस्मिन् यज्ञे स्वधया मदन्तोऽधि ब्रुवन्तु ते वन्त्वस्मान्। ओम आगच्छन्तु मे पितर इमं गृह्णन्तु जलाञ्जलिम्। अमुक गोत्रः अस्मत्पिता अमुक शर्मा वसुरूपस्तृप्यतामिदन्तिलोदकम् तस्मै स्वधा नमः तस्मै स्वधा नमः तस्मै स्वधा नमः। अमुक गोत्रः अस्मत्पितामह अमुक शर्मा रुद्ररूपस्तृप्यतामिदं तिलोदकम् तस्मै स्वधा नमः तस्मै स्वधा नमः तस्मै स्वधा नमः। अमुक गोत्रः अस्मत्प्रपितामहः अमुक शर्मा आदित्यरूपस्तृप्यतामिदं तिलोदकम् तस्मै स्वधा नमः तस्मै स्वधा नमः तस्मै स्वधा नमः। अमुक गोत्रा अस्मन्माता अमुकी देवी वसुरूपा तृप्यतामिदं तिलोदकम् तस्यै स्वधा नमः तस्यै स्वधा नमः तस्यै स्वधा नमः। अमुक गोत्रा अस्मत्पितामही अमुकी देवी रुद्ररूपा तृप्यतामिदं तिलोदकम् तस्यै स्वधा नमः तस्यै स्वधा नमः तस्यै स्वधा नमः। अमुक गोत्रा अस्मत्प्रपितामही अमुकी देवी आदित्यरूपा तृप्यतामिदं तिलोदकम् तस्यै स्वधा नमः तस्यै स्वधा नमः तस्यै स्वधा नमः। इसके बाद अधोपठित वेद मंत्रों के द्वारा पितृतीर्थ से जल गिराता रहे। ओम उदीरतामवर उत्परास उन्मध्यमाः पितरः सौम्यासः असौम्य ईयुरभृकारितज्ञास्ते नो वन्तु पितरो हवेखु अंगिरसो नः पितरो नवग्वा अथर्बाणो भृगवः सौम्यासः तेषां भयगुं सुमतौ यज्ञियानामपि भद्रे सौमनसे स्याम। ओम आयन्तु नः पितरः सौम्यासोऽग्निष्वात्ताः पथिभिर्देवयानैः अस्मिन् यज्ञे स्वधया मदन्तोऽधिब्रुवन्तु ते वन्त्वस्मान्। ऊर्जं वहन्तेरमृतं घृतं पयः कीलालं परिश्रुतं स्वधास्थ तर्पयत मे पितॄन्।
ॐ पितृभ्यः स्वधायिभ्यः स्वधा नमः पितामहेभ्यः स्वधायिभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायिभ्यः स्वधा नमः अक्षन्नपितरो मीमदन्तपितरो तीत्रिपन्तपितरः पितरः शुन्धध्वम् ॐ ये चेह पितरो ये च नेह यांश्च विद्म याम् उच न प्रविद्म त्वं वेत्थ यति ते जातवेदः स्वधाभिर्यज्ञगुं सुकृतं जुषस्व ॐ मधुबादारिताय ते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्त्वोषधीः मधुनक्तमुदोषसो मधुमत्पार्थिवगुंरजः मधुद्यौरस्तु नः पीता मधुमान्नो वनस्पतिर्मधुमाङ्गस्तु सूर्यः माध्वीर्गावो भवन्तु नः ॐ मधु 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 त्रिप्यध्वं त्रिप्यध्वं त्रिप्यध्वम् ॐ नमो वः पितरो रसाय नमो वः पितरः शोषाय नमो वः पितरो जीवाय नमो वः पितरः स्वधायै नमो वः पितरो घोराय नमो वः पितरो मन्यवे नमो वः पितरः पितरो नमो वो गृहान्नः पितरो दत्त सतो वः पितरो द्वेक्मैतद्वः पितरो वास आधत्त ॐ देवासुरास्तथा यक्षा नागा गन्धर्वराक्षसाः पिशाचा गुह्यकाः सिद्धाः कूष्माण्डास्तरवः खगाः जलेचरा भूनिलया वायुवाधाराश्च जन्तवः तृप्तिमेते प्रयान्त्याशु मद्दत्तेनाम्बुनाखिलाः नरकेषु समस्तेषु यातनासु च ये स्थिताः तेषामाप्यायनायैतद्दीयते सतिलं मया ये वान्धवा बान्धवाश्च येऽन्यजन्मनि बान्धवाः ते तृप्तिमखिलायान्तु यश्चास्मत्तोऽभिवाञ्छते ये मे कुले लुप्तपिण्डाः पुत्रदारविवर्जिताः तेषां हि दत्तमक्षय्यमिदमस्तु तिलोदकम् आब्रह्मस्तम्भपर्यन्तं देवर्षिपितृमानवाः तृप्यन्तु पितरः सर्वे मातृमातामहादयः अतीतकुलकोटीनां सप्तद्वीपनिवासिनाम्
आब्रह्मभुवनाल्लोकादिदमस्तुतिलोदकम् ये के चास्मत्कुले जाता अपुत्रा गोत्रिणो मृताः ते गृह्णन्तु मया दत्तं वस्त्रनिष्पीडनोदकम् भीष्मः शान्तनवो वीरः सत्यवादी जितेन्द्रियः आभिरद्भिरवाप्नोतु पुत्रपौत्रोचितां क्रियाम् नमो विवश्वते ब्रह्मन् भास्वते विष्णुतेजसे जगत्सवित्रे शुचये सवित्रे कर्मदायिने ॐ प्राच्यै नमः ॐ इन्द्राय नमः ॐ आग्नेयै नमः ॐ अग्नये नमः ॐ दक्षिणायै नमः ॐ यमाय नमः ॐ नैऋत्यै नमः ॐ निरृतये नमः ॐ प्रतीच्यै नमः ॐ वरुणाय नमः ॐ वायव्यै नमः ॐ वायवे नमः ॐ उदीच्यै नमः ॐ कुबेराय नमः ॐ ऐशान्यै नमः ॐ ईशानाय नमः ॐ ऊर्ध्वायै नमः ॐ ब्रह्मणे नमः ॐ अधरायै नमः ॐ अनन्ताय नमः ॐ ब्रह्मणे नमः ॐ अग्नये नमः ॐ पृथिव्यै नमः ॐ ओषधिभ्यो नमः ॐ वाचे नमः ॐ वाचस्पतये नमः ॐ महद्भ्यो नमः ॐ विष्णवे नमः ॐ अद्भ्यो नमः ॐ अपाम्पतये नमः ॐ वरुणाय नमः अनेन यथाशक्तिकृतेन देवर्षिमनुष्यपितृतर्पणाख्येन कर्मणा भगवान् पितृस्वरूपी जनार्दन वासुदेवः प्रीयतां न मम ॐ तत्सद्ब्रह्मार्पणमस्तु प्रमादात् कुर्वतां कर्म प्रच्यवेताध्वरेषु यत् स्मरणादेव तद्विष्णोः सम्पूर्णं स्यादिति श्रुतिः यस्य स्मृत्या च नामोक्त्या तपोयज्ञक्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्देतमच्युतम् यत्पादपङ्कजस्मरणात् यस्य नाम जपादपि न्यूनं कर्म भवेत् पूर्णं तं वन्दे साम्बमीश्वरम् ॐ विष्णवे नमः ॐ विष्णवे नमः ॐ विष्णवे नमः इति तर्पणविधिः।